नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। प्रमुख चलचित्र नटस्य श्री मोहनलाल महोदयस्य माता श्रीमती शान्तकुमारी अम्म महोदयायाः अन्त्येष्टिः अनन्तपुरी जिल्लायां मुडुवन्मुगल् देशस्थ परिवारगृहभूमौ बुधवारे मध्याह्ने कृतः अस्ति। मुख्यमंत्री श्री पिणराई विजयन महोदय अभिभाव्य राष्ट्रीय संस्कृति चलचित्र मेखला प्रमुखाः तत्र आगत्य अनुशोचनानि कृतानि सन्ति। अतीत 40 वर्षाणि उपरि मोहनलाल महोदयस्य प्रियगृहम् अस्ति मुगवल्मुगल् देशस्थं भवनं। कोच्चि देशस्थ एळवक्कर स्थिते गृहे एव सा मृता आसीत्। आगामिनि दिने कोच्चि देशात् मृतदेहम् अनन्तपुरीम् आनीय एव अन्त्येष्टिः समभवत्। परेदः विश्वनाथन नायर महोदयः भर्ता प्यारेलाल सुधश्च आसीत्। सा 90 वयस्का आसीत्। पक्षाघात् परं सा चिकित्सायाम् आसीत्। आदराञ्जलयः। प्रमुखस्य विनोदयात्रा संघस्य अल हिंद विमानयात्रा संघस्य विमानसेवनयात्रा झटित्येव प्राबल्ये आगमिष्यति। भारतराष्ट्रे आभ्यन्तरे विमानसेवां कर्तुं केन्द्रव्योमयान मन्त्रालयस्य प्राथमिक अनुमतिः संघस्य लब्धः अस्ति। प्रथमदले संघस्य 3 विमानानि एव आभ्यन्तरयात्रासु आगच्छन्ति। यदि कृत्यतया यात्राप्रवर्तनानि कुर्वन्ति तर्हि अन्ताराष्ट्रतले अपि प्रवेष्टुं शक्यते। 20 संख्यकानि विमानानि यदि सञ्जातानि सन्ति तर्हि आभ्यन्तरसेवनानि कर्तुं शक्यन्ते इति अल हिंद संघाध्यक्षः श्री मुहम्मद हारिस् न्यवेदयत्। विदेशसेवनेषु प्रामुख्यं च UAE राष्ट्रं च भवेत्। धन्यवादः।